Namaste friends. Happy Navaratri. On this auspicious second day of Navaratri, we will be chanting the Parvati Sahasranama Stotra from Kurma Purana. This stotra is found in the Purva Bhaga of Kurma Purana in Dwadasha Adhyaya. The name of the Adhyaya is Devi Mahatmyam. This is different from the Devi Mahatmyam in the Markandeya Purana. This is the Devi Mahatmyam, the glory of Devi, which is told in the Kurma Purana. There, the birth of Parvati is narrated and a Sahasranama of goddess Parvati, Uma, is sung by Himavan. Mena says to Himavan, Pashya balamimam rajan rajiva sadrishananam hitaya sarvabhutanam jata cha tapasavayoh sopi drishtva tatah devim tarunaditya sannibham kapardinim chaturvaktram त्रिनेत्रामतिलालसाम् अष्टहस्तां विशालाक्षीं चन्द्रावयवभूषणां निर्गुणां सगुणां साक्षात् सदसद्व्यक्तिवर्जितां प्रणम्य शिरसा भूमौ तेजसा चातिविह्वलः भीतः कृताञ्जलिस्तस्याः प्रोवाच परमेश्वरीम्. When Mena shows the little goddess, the just born goddess to Himavan, Mena says, O Himavan, Rajan, O king, look at this child. She has beautiful eyes like that of the lotuses. For the welfare of all the beings, she has manifested, she has born by the virtue of our penance and austerity. Tapasa avayoh. Both of us had penanced, and by the effect of all our good karma, tapas, she is born to us. Himavan, after seeing Devi in Aruna Varna, Taruna Aditya Sannibham, with the color hue of the rising sun. She has jata juta, kapardinim. She has long twisted matted locks of hair. She has four heads, four faces, chaturvaktram, trinetram. She has three eyes in every face of hers. She has 8 hands. She has wide eyes. She is adorned with the crescent moon on her crown. You cannot say whether she is the formless, attributeless Brahman which is beyond all definable forms and attributes, nirguna, or she has just manifested a form to bless this couple. Though she is nirguna, like without forms and attributes, she is not limited. She can assume any form and attribute at will. So she has taken a form, but she is formless. Sad, Asat, Vyakti, Varjitam. She is beyond the Karya Karana, cause and effect of this world. Everything in this world is Karya Karana Sambandha, the cause and effect. She is beyond cause and effect. To her, Himavan bows down and Himavan prostrate before her with his head down. Pranamya Shirasa Bhumau. He touched his head on the ground out of respect. And he, the Himavan, was anxious because of the limitless brightness of the goddess. Tejasa cha ativihvalaha bhitaha. So, Himavan knows it is the goddess, but due to this majesty and limitlessness, anybody could not handle. He is afraid. A respectful fear is there in his mind. So he folded and joined his hands in fear and respect. This fear is a respectful fear. A dear son who respects His mother above all, how would he stand before her with respectful eyes and hands? In such a posture he stands and he talks to the goddess. Himavan asks her, like, who is she? Though he can just assume that this is the goddess, he wants to know. So he starts asking, Ka tvam devi visalakshi shashankavalayankite na jane tvamaham vatse yathavad bruhi pricchate. O goddess, who are you? O goddess with wide eyes and adorned with crescent moon. Who are you? I am not able to know whom you actually are. O Vatse, O dear child, though he understands that she is the goddess, since she was born to him, that fatherly love is also sprouting out of him. So he calls her Vatse, O dear child, tell me who are you factually. Yathavat, tell me factually because I am asking you politely. Girindra vachanam shrutva tatah sa parameshwari vyajahara mahashailam yoginam abhayaprada. After listening to the words of the great mountain, the king of mountains, Girindra, Parameshwari, the greatest goddess, started talking to the great mountain. Who is she? She is one who blesses the yogis and makes them fearless. She who is the giver of fearless state to the yogis. She starts talking. Devyuvacha Mam vidhi paramam shaktim parameshwaram ananyam avyayamekam yam pashyanti mumukshavaha. Understand that I am the supreme power of the supreme reality, Parabrahman, Parameshwara, Lord Shiva. I am his ultimate power, Paramam Shaktim, and I am non-different to him. Ananyam, Avyayam, I am changeless and I am the only reality. I am one, Ekam, whom those who want to be liberated look upon. They always concentrate on me. They also always depend on me. They always see me. They always direct their senses towards me. Am pashyanti mumukshavaha. Those who want liberation direct their eyes and their senses towards me. They always try to concentrate on me and see me. That is their goal. Aham vai sarva bhavanam atma sarvantara shiva shashvataishvarya vijnana murtihi sarva pravartika. I am the Atman of everything that exists. I am beyond everything. I am the embodiment of auspiciousness. I have eternal power and wisdom. I am the embodiment of eternal power and wisdom. I inspire everything. I make everything happen. Sarva pravritika. I run the whole world. I run everything. I control everything. Ananta ananta mahima samsararnavatarini. I am endless and my glory is also endless. My power is endless. I am the one who rescues the beings from the ocean of samsara. That is, I liberate them. Samsara aranava tarini. And also in the world, I help them cross the ocean of samsara, meaning I help them cross all their hindrances and troubles in this world. As Durga Sukta mentioned, she is like a boat to the one drowning in the midst of the sea. Naveva sindhum duritat agni. Then she continues. Divyam dadami te chakshuhu pashya me rupamaishwaram etavaduktva vijnanam dhatva himavate swayam swam rupam darshayamasa दिव्यं तत्पारमेश्वरम् कोटिसूर्यप्रतीकाशं तेजोबिम्बं निराकुलम्. She says to Himavan that I will grant you with the divine eyes, the eyes of wisdom, the Shastra Drishti. I will give you the eyes through which you can see the reality. See my Aishwaram Rupam, see my form which is divine, which is the world form, Vishwarupa. Saying this, to Himavan she gave Vijnanam. What is that divine eyes? Vijnanam, Vishesha Jnanam, special wisdom. That is what is said as the eyes here. Then she showed him her form. How was that form? That is Divyam, that is divine in nature, that is Parameshwaram, that is the form of supreme Godhood. How was it? It was like millions and millions of suns' brightness which has joined as one. Tejo Bimbam, the unification of all brightness. Nirakulam, it does not have anything which shakes it. It is calm and peaceful. It is not stressed. It contains everything in itself. Such a form. Jwala Mala Sahasradhyam Kalanala Damsha Karalam Durdharsham Jata Mandala Manditam. It is also like thousands of fire, thousands of great fire of the time of the dissolution. Kala Anala is nothing but the fire of time which devours everything. The fire in the time of Mahapralaya which burns everything that exists. She is 100 times equivalent of that Kala Anala. She looks as if she is hundreds of Kala Anala and thousands of fire. With Jwala Mala, the garlands of fire is surrounding her. She is emitting fire all around her. And how is her teeth? Damstra Karalam, like her fang-like tooths. How is it? It is Durdarsham. It is, no one can conceive it in their mind. It is such unimaginable and terrific. And she has long matted locks of hair. Kiritinam gada hastam Shankha chakradaram tatha. That form is adorned with crown. She has a mace in her hand, conch, discus and all. Trishula hastam cha ghora rupam bhayanakam. She has the great trident in her hand. The form is ferocious. It instills fear in the hearts of those who see it. But at the same time, Prashantam Saumyavadanam Anantascharya Samyutam Chandravayava Lakshmanam Chandrakoti Samaprabham. But when you look at her continuously, you understand that though the outer appearance is so fearful and fierce and terrific, her face is very calm and pleasing. You look at her, she is at complete peace, and that is expressed through her face, and that itself is limitless wonder. To add to it, she has the crescent moon in her head, and she also emits the grace and the cool light of moons, millions of moonlight emitting out of her body. The light amounts to the light as though millions of moon can produce. Such light. So she is showing both in one form, the Ghora Rupa and Shiva Rupa. The most pleasant and utmost ferocious form, because the greatest reality, the supreme Godhood, is where these both ends meet. Now her physical form and her weapons are described. She is adorned with a crown. She has a gada, a mace, and her leg has anklets, and she is adorned with beautiful garlands. Divya Gandha Anulepanam. The divine fragrance is smeared all over her body. Kiritinam gada hastam nupurairupashobhitam divyamalyambaradharam divyagandhanulepanam shankachakradharam kamyam trinetram krittivasasam andastham chandabahyastam bahyamabhyantaram param. She holds conch and discus. She is having a very pleasing form. She has three eyes. She is covered with skin of elephant. She is in the universe. She is beyond the universe. She is inside and out. She is the supreme. Sarva Shaktimayam Shubhram Sarvakaram Sanatanam Brahmendropendra Yogindraihi Vandyamana Padambujam. She is all the energy that exists. Sarva Shaktimayam. She is the embodiment of all power, all energy. She is clean. Shubhram. Here Shubhram can mean white, Shubhram can mean pure. She is very pure. Sarvakaram. She has manifested in all the forms. She is the world, she is beyond the world, she is the God, she is everything. Sanatanam, she is eternal. Brahma, Indra, Upendra, Vishnu and all the yogis worship her divine feet. Lotus-like feet is worshipped by them. Sarvatah panipadantam sarvatokshishiromukam sarvamavritya tishtantam dadarsha parameshwaram. Her legs, her hands, her faces are all over. Everywhere it is her faces, her legs, her hands. That is, every hand is her hand, every face is her face. Our own face is also her face. Everything is her own and everything is her own reflection. She sees through everything. She has her eyes everywhere. Means nothing can be hidden from her. All the minds are hers. All the faces are hers. She has covered everything with her. Sarvam avritya tishtantam. The Upanishad says, Isha vasyam idam sarvam yatkincha jagatyam jagat. The whole world is covered by Brahman, the supreme reality. The supreme reality covers the whole world. The world is just a mere reflection of this Brahman. So same thing, Devi is none other but Brahman. So she is the one who has covered everything, that is pervaded everything, and she is still standing. Dadarsha, this was seen by Himavan. Drishtva tadidrisham rupam devya maheshwaram param bhayena cha samavishtaha saraja hrishtamanasaha. Having seen this powerful form of the goddess, the king was struck by fear. But he was also struck by happiness. Both he is experiencing. Hrishtamanasaha, with utmost happiness in his mind, but there is fear also, seeing this glory, this magnificent glory, this excellence which is beyond the world. Then what he does? Atmanyadhaya chatmanam omkaram samanusmaran namnamashtasahasrena tushtava parameshwarim. Then he concentrates inward, because he sees this glory outwards. He concentrates who he is, concentrates that he is Atman and he is non-dual to the goddess. Atmani Atmanam Adhaya. He brings his concentration mind to his own self. With all self-awareness, he chants the Omkara and remembers continuously the Omkara. Then with 1008 names, he praises and pleases Parameshwari. Now that the Purva Peetika has been explained, let me chant the stotra once again without talking in between. Menovacha Pashya balamimam rajan Rajiva sadrishananam Hitaya sarvabhutanam Jata cha tapasavayoh Sopi drishtva tatah devim Tarunaditya sannibham Kapardinim chaturvaktram Trinetramatilalasam Ashtahastam Vishalakshim Chandravayavabhushanam Nirgunam Sagunam Sakshat Sadasadvyaktivarjitam Pranamya shirasa bhumau Tejasa chati vihvalaha Bhitah kritanjalistasyaha Provacha parameshwarim. Himavanuvacha Ka tvam devi vishalakshi Shashankavayavankite Na jane tvamaham bale Yathavad bruhi pritchate. Girindravachanam shrutva Tatah sa parameshwari Vyajahara mahashailam Yoginam abhayaprada. Devyuvacha Mam vidhi paramam shaktim Parameshwaramashrayam Ananyam avyayamekam Yam pashyanti mumukshavaha Aham vai sarvabhavanam Atma sarvantara shiva Shashvataishvarya vijnanamurtihi sarvapravartika Ananta mahima Samsararnavatarini Divyam dadami te chakshuhu Pashya me rupamaishwaram. Yetavaduktva vijnanam Datva himavate swayam Swam rupam darshayamasa Divyam tat parameshwaram Koti surya pratikasham Tejo bimbam nirakulam Jwalamala sahasradhyam Kalanala shatopamam Damshra karalam durdharsham Jatamandalam Kiritinam gadahastam Shankachakradharam tatha Trishulavarahastam cha Ghorarupam bhayanakam Prashantam saumyavadanam Anantascharya samyutam. चन्द्रावयवलक्ष्माणं चन्द्रकोटिसमप्रभम् किरीटिनं गदाहस्तं नूपुरैरुपशोभितं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं शङ्खचक्रधरं काम्यं त्रिनेत्रं कृत्तिवाससम् अण्डस्थं चाण्डबाह्यस्थं बाह्यमभ्यन्तरं परम् सर्वशक्तिमयं शुभ्रं सर्वाकारं सनातनम् ब्रह्मेन्द्रोपेन्द्रयोगीन्द्रैः वन्द्यमानपदाम्बुजम् सर्वतः पाणिपादान्तं सर्वतोक्षिशिरोमुखम् सर्वमावृत्य तिष्ठन्तं ददर्श परमेश्वरम् दृष्ट्वा तदीदृशं रूपं देव्या माहेश्वरं परं भयेन च समाविष्टः स राजा हृष्टमानसः। आत्मन्याधाय चात्मानम् ओंकारं समनुस्मरन् नाम्नामष्टसहस्रेण तुष्टाव परमेश्वरीम्। हिमवानुवाच शिवो मा परमाशक्तिः अनन्ता निष्कलामला शान्ता माहेश्वरी नित्या शाश्वती परमाक्षरा अचिन्त्या केवलानन्त्या शिवात्मा परमात्मिका अनादिरव्यया शुद्धा देवात्मा सर्वगाचला एकानेकविभागस्था मायातीता सुनिर्मला महामाहेश्वरी सत्या महादेवी निरञ्जना काष्ठा सर्वान्तरस्था च चिच्छक्तिरतिलालसा नन्दा सर्वात्मिका विद्या ज्योतिरूपामृताक्षरा शान्तिः प्रतिष्ठा सर्वेषां निवृत्तिरमृतप्रदा व्योममूर्तिर्व्योमलया व्योमाधाराच्युतामरा अनादिनिधना मोघा कारणात्मा कुलाकुला स्वतः प्रथमजानाभिः अमृतस्यात्मसंश्रया प्राणेश्वरप्रिया माता महामहिषघातिनी प्राणेश्वरी प्राणरूपा प्रधानपुरुषेश्वरी महामाया सुदुष्पूरा मूलप्रकृतिरीश्वरी सर्वशक्तिकलाकारा ज्योत्स्ना द्यौर्महिमास्पदा सर्वकार्यनियन्त्री च। सर्वभूतेश्वरेश्वरी। संसारयोनिः सकला सर्वशक्तिसमुद्भवा। संसारपोता दुर्वारा दुर्निरीक्ष्या दुरासदा। प्राणशक्तिः प्राणविद्या योगिनी परमाकला। महाविभूतिर्दुर्दर्शा मूलप्रकृतिसम्भवा। अनाद्यनन्तविभवा परमाद्यापकर्षिणी। सर्गस्थित्यन्तकरिणी सुदुर्वाच्या दुरत्यया। शब्दयोनिःशब्दमयी नादाख्यानादविग्रहा। अनादिरव्यक्तगुणा महानन्दा सनातनी। आकाशयोनिर्योगस्था महायोगेश्वरेश्वरी। महामाया सुदुष्पारा मूलप्रकृतिरीश्वरी। प्रधानपुरुषातीता प्रधानपुरुषात्मिका। पुराणी चिन्मयी पुंसामादिः पुरुषरूपिणी। भूतान्तरात्मा कूटस्था महापुरुषसंज्ञिता। जन्ममृत्युजरातीता सर्वशक्तिसमन्विता। व्यापिनी चानवच्छिन्ना प्रधानानुप्रवेशिनी। क्षेत्रज्ञशक्तिरव्यक्तलक्षणा मूलवर्जिता। अनादिमाया सम्भिन्ना त्रितत्त्वा प्रकृतिग्रहा। महामाया समुत्पन्ना तामसी पौरुषी ध्रुवा। व्यक्ता व्यक्तात्मिका कृष्णः रक्ता शुक्ला प्रसूतिका। अकार्या कार्यजननी नित्यं प्रसवधर्मिणी। सर्गप्रलयनिर्मुक्ता सृष्टिस्थित्यन्तधर्मिणी। ब्रह्मगर्भा चतुर्विंशा पद्मनाभाच्युतात्मिका। वैद्युती शाश्वती योनिः जगन्मातेश्वरप्रिया। सर्वाधारा महारूपा सर्वैश्वर्यसमन्विता। विश्वरूपा महागर्भा विश्वेशेच्छानुवर्तिनी। महीयसी ब्रह्मयोनिः महालक्ष्मी समुद्भवा। महाविमानमध्यस्था महानिद्रात्महेतुका। सर्वसाधारणी सूक्ष्मा ह्यविद्या परमार्थिका। अनन्तरूपानन्तस्था देवी पुरुषमोहिनी। अनेकाकारसंस्थाना कालत्रयविवर्जिता। ब्रह्मजन्मा हरेर्मूर्तिः ब्रह्मविष्णुशिवात्मिका। ब्रह्मेश विष्णुजननी ब्रह्माख्या ब्रह्मसंश्रया। व्यक्ता प्रथमजा ब्राह्मी महती ज्ञानरूपिणी वैराग्यैश्वर्यधर्मात्मा ब्रह्ममूर्तिर्हृदि स्थिता। अपां योनिः स्वयं भूतिः मानसी तत्त्वसम्भवा ईश्वराणी च शर्वाणी शङ्करार्धशरीरिणी भवानी चैव रुद्राणी महालक्ष्मीरथाम्बिका। महेश्वरसमुत्पन्ना भुक्तिमुक्तिफलप्रदा सर्वेश्वरी सर्ववन्द्या नित्यं मुदितमानसा। ब्रह्मेन्द्रोपेन्द्रनमिता शङ्करेच्छानुवर्तिनी ईश्वरार्धासनगता महेश्वरपतिव्रता सकृद्विभाता सर्वार्ति समुद्रपरिशोषिणी पार्वती हिमवत्पुत्री परमानन्ददायिनी गुणाढ्या योगजा योग्या ज्ञानमूर्तिर्विकासिनी सावित्री कमला लक्ष्मीः श्रीरनन्तोरसि स्थिता। सरोजनिलया मुद्रा योगनिद्रासुरार्दिनी सरस्वती सर्वविद्या जगज्ज्येष्ठा सुमङ्गला वाग्देवी वरदा वाच्या कीर्तिः सर्वार्थसाधिका योगेश्वरी ब्रह्मविद्या महाविद्या सुशोभना गुह्यविद्यात्मविद्या च धर्मविद्यात्मभाविता स्वाहा विश्वम्भरा सिद्धिः स्वधा मेधा धृतिश्रुतिः नीतिः सुनीतिः सुकृतिः माधवी नरवाहिनी पूज्या विभावरी सौम्या भोगिनी भोगशायिनी शोभावशङ्करी लोला मालिनी परमेष्ठिनी त्रैलोक्यसुन्दरी रम्या सुन्दरी कामचारिणी महानुभावा सत्त्वस्था महामहिषमर्दिनी पद्ममाला पापहरा विचित्रा मुकुटानना कान्ता चित्राम्बरधरा दिव्याभरणभूषिता हंसाख्या व्योमनिलया जगत्सृष्टिविवर्धिनी निर्यन्त्रा यन्त्रवाहस्था नन्दिनी भद्रकालिका आदित्यवर्णा कौमारी मयूरवरवाहना वृषासनगता गौरी महाकाली सुरार्चिता अदितिर्नियता रौद्रा पद्मगर्भा विवाहना विरूपाक्षी लेलिहाना महापुरनिवासिनी महाफलानवद्याङ्गी कामरूपा विभावरी विचित्ररत्नमुकुटा प्रणतार्तिप्रभञ्जनी। कौशिकी कर्षणी रात्रिः त्रिदशार्तिविनाशिनी बहुरूपा स्वरूपा च विरूपा रूपवर्जिता भक्तार्तिशमनी भव्या भवभारविनाशनी निर्गुणा नित्यविभवा निस्सारा निरपत्रपा यशस्विनी सामगीतिः भवाङ्गनिलयालया दीक्षा विद्याधरी दीप्ता महेन्द्रविनिपातिनी सर्वातिशायिनी विश्वा सर्वसिद्धिप्रदायिनी सर्वेश्वरप्रिया भार्या समुद्रान्तरवासिनी अकलङ्का निराधारा नित्यसिद्धा निरामया कामधेनुर्बृहद्गर्भा धीमती मोहनाशिनी निस्सङ्कल्पा निरातङ्का विनया विनयप्रिया ज्वालामाला सहस्राढ्या देवदेवी मनोमयी महाभगवती बर्गा वासुदेवसमुद्भवा महेन्द्रोपेन्द्रभगिनी भक्तिगम्या परावरा ज्ञानज्ञेया जरातीता वेदान्तविषया गतिः दक्षिणा दहना माया सर्वभूतनमस्कृता योगमाया विभागज्ञा महामोहा महीयसी सन्ध्या सर्वसमुद्भूतिः ब्रह्मवृक्षाश्रया नतिः बीजाङ्कुरसमुद्भूतिः महाशक्तिर्महामतिः ख्यातिः प्रज्ञाचितिः सच्चिन्महाभोगीन्द्रशायिनी विकृतिः शांसरी शास्तिः गणगन्धर्वसेविता वैश्वानरी महाशाला देवसेना गुहप्रिया महारात्रिः शिवानन्दा शची दुःखप्रणाशिनी इज्या पूज्या जगद्धात्री दुर्विज्ञेया सुरूपिणी तपस्विनी समाधिस्था त्रिनेत्रा दिवि संस्थिता गुहाम्बिका गुणोत्पत्तिः महापीठामरुत्सुता हव्यवाहान्तरागादिः हव्यवाहसमुद्भवा जगद्योनिर्जगन्माता जन्ममृत्युजरातिगा बुद्धिमाता बुद्धिमती पुरुषान्तरवासिनी तरस्विनी समाधिस्था त्रिनेत्रा दिवि संस्थिता सर्वेन्द्रियमनोमाता सर्वभूतहृदि स्थिता संसारतारिणी विद्या ब्रह्मवादिमनोलया ब्रह्माणी बृहती ब्राह्मी ब्रह्मभूता भवारणी हिरण्मयी महारात्रिः संसारपरिवर्तिका सुमालिनी सुरूपा च भाविनी तारिणी प्रभा। उन्मीलिनी सर्वसहा सर्वप्रत्ययसाक्षिणी सुसौम्या चन्द्रवदना ताण्डवासक्तमानसा। सत्त्वशुद्धिकरी शुद्धिः मलत्रयविनाशिनी जगत्प्रिया जगन्मूर्तिः त्रिमूर्तिरमृताश्रया निराश्रया निराहारा निरङ्कुरवनोद्भवा चन्द्रहस्ता विचित्राङ्गी स्रग्विणी पद्मधारिणी पारावरविधानज्ञा महापुरुषपूर्वजा विद्येश्वरप्रिया विद्या विद्युज्जिह्वा जितश्रमा विद्यामयी सहस्राक्षी सहस्रवदनात्मजा सहस्ररश्मिः सत्त्वस्था महेश्वरपदाश्रया क्षालिनी सन्मयी व्याप्ता तैजसी पद्मबोधिका महामायाश्रया मान्या महादेवमनोरमा व्योमलक्ष्मी सिंहरथा चेकितानामितप्रभा वीरेश्वरी विमानस्था विशोका शोकनाशिनी अनाहता कुण्डलिनी नलिनी पद्मवासिनी सदानन्दा सदा कीर्तिः सर्वभूताश्रयस्थिता वाग्देवता ब्रह्मकला कलातीता कलारणी ब्रह्मश्रीर्ब्रह्महृदया ब्रह्मविष्णुशिवप्रिया व्योमशक्तिः क्रियाशक्तिः ज्ञानशक्तिः परागतिः क्षोभिका बन्धिका भेद्या भेदाभेदविवर्जिता अभिन्नाभिन्नसंस्थाना वंशिनी वंशहारिणी गुह्यशक्तिर्गुणातीता सर्वदा सर्वतोमुखी भगिनी भगवत्पत्नी सकलाकालकारिणी सर्ववित् सर्वतो भद्रा गुह्यातीता गुहावलिः प्रक्रिया योगमाता च गंगा विश्वेश्वरेश्वरी कपिला कापिला कांता कनकाभा कलांतरा पुण्या पुष्करिणी भोक्त्रीः पुरंदरपुरस्सरा पोषिणी परमैश्वर्यभूतिदा भूतिभूषणः पंचब्रह्मसमुत्पत्तिः परमार्थार्थविग्रह धर्मोदया भानुमती योगिज्ञेया मनोजवा योगिज्ञेय मनोजवा मनोहरा मनोरस्था तापसी वेदरूपिणी वेदशक्तिर्वेदमाता वेदविद्या प्रकाशिनी योगेश्वरेश्वरी माता महाशक्तिर्मनोमयी विश्वावस्था वियन्मूर्तिः विद्युन्माला विहायसी किन्नरी सुरभिर्वन्द्या नन्दिनी नन्दिवल्लभा भारती परमानन्दा। परापरविभेदिका सर्वप्रहरणोपेता काम्या कामेश्वरेश्वरी अचिन्त्याचिन्त्य विभवा हृल्लेखा कनकप्रभा कूष्माण्डी धनरत्नाढ्या सुगन्धा गन्धदायिनी त्रिविक्रमपदोद्भूता धनुष्पाणिः शिवोदया सुदुर्लभा धनाध्यक्षा धन्या पिङ्गललोचना शान्तिः प्रभावती दीप्तिः पङ्कजायतलोचना आद्या हृत्कमलोद्भूता गवां माता रणप्रिया सत्क्रिया गिरिजा शुद्धिः नित्यपुष्टा निरन्तरा दुर्गा कात्यायनी चण्डी चर्चिका शान्तविग्रहा हिरण्यवर्णा रजनी जगद्यन्त्रप्रवर्तिका मन्दराद्रिनिवासा च शारदा स्वर्णमालिनी रत्नमाला रत्नगर्भा पृथ्वी विश्वप्रमाथिनी पद्मानना पद्मनिभा नित्यतुष्टामृतोद्भवा धुन्वती दुःप्रकम्पा च सूर्यमाता दृषद्वती महेन्द्रभगिनी मान्या वरेण्या वरदायिका कल्याणी कमलावासा पञ्चचूडा वरप्रदा वाच्या वरेश्वरी वन्द्या दुर्जया दुरतिक्रमा कालरात्रिर्महावेगा वीरभद्रप्रिया हिता भद्रकाली जगन्माता भक्तानां भद्रदायिनी कराळा पिङ्गलाकारा कामबेधा महामदा यशस्विनी यशोदा च षडध्वपरिवर्तिका शङ्खिनी पद्मिनी सङ्ख्या साङ्ख्ययोगप्रवर्तिका चैत्रा संवत्सरारूढा जगत्सम्पूरणी ध्वजा शाम्भरिः केचरी स्वस्था कम्बुग्रीवा कलिप्रिया खगध्वजा खगारूढा परार्या परमालिनी ऐश्वर्यपद्मनिलया विरक्ता गरुडासना जयन्ती हृद्गुहा गम्या गह्वरेष्ठा गणाग्रणीः सङ्कल्पसिद्धा साम्यस्था सर्वविज्ञानदायिनी कलिकल्पविहन्त्री च गुह्योपनिषदुत्तमा निष्ठा दृष्टिः स्मृतिर्व्याप्तिः पुष्टिस्तुष्टिः क्रियावती विश्वामरेश्वरेशाना भुक्तिमुक्तिः शिवामृता लोहिता सर्पमाला च भीषणी वनमालिनी अनन्तशयनानन्ता नरनारायणोद्भवा नारसिंही दैत्यमथनी शङ्खचक्रगदाधरा सङ्कर्षणसमुत्पत्तिरम्बिका पादसंश्रया महाज्वाला महामूर्तिः सुमूर्तिः सर्वकामधुक् सुप्रभा सुस्थना सौरी धर्मकामार्थमोक्षदा भ्रूमध्यनिलया पूर्वा। पुराणपुरुषारणिः महाविभूतिदा मध्या सरोजनयना समा अष्टादशभुजानाद्या नीलोत्पलदलप्रभा सर्वशक्त्यासनारूढा सर्वधर्मार्थवर्जिता वैराग्यज्ञाननिरता निरालोका निरिन्द्रिया विचित्रगहनाधारा शाश्वतस्थानवासिनी स्थानेश्वरी निरानन्दा त्रिशूलवरधारिणी अशेषदेवतामूर्तिः देवतावरदेवता गणाम्बिका गिरेः पुत्री निशुम्भविनिपातिनी अवर्णा वर्णरहिता त्रिवर्णा जीवसम्भवा अनन्तवर्णानन्यस्था शङ्करी शान्तमानसा आगोत्रा गोमती गोप्त्री गुह्यरूपा गुणोत्तरा गौर्गीर्गव्यप्रिया गौणी गणेश्वरनमस्कृता सत्यमाता सत्यसन्धा त्रिसन्ध्या सन्धिवर्जिता सर्ववादाश्रया संख्या सांख्ययोगसमुद्भवा असंख्येया अप्रमेयाख्या शून्या शुद्धकुलोद्भवा बिन्दुनादसमुत्पत्तिः शम्भुवामा शशिप्रभा विषङ्गा भेदरहिता मनोज्ञा मधुसूदनी महाश्री श्रीसमुत्पत्तिः तमः पारे प्रतिष्ठिता त्रितत्त्वमाता त्रिविधा सुसूक्ष्मपदसंश्रया शान्ता भीता मलातीता निर्विकारा निराश्रया शिवाख्या चित्तनिलया शिवज्ञानस्वरूपिणी दैत्यदानवनिर्मात्री काश्यपी कालकर्णिका शास्त्रयोनिः क्रियामूर्तिः चतुर्वर्गप्रदर्शिका नारायणी नरोद्भूतिः कौमुदी लिङ्गधारिणी कामुकी ललिता भावा परापरविभूतिदा परान्तजातमहिमा बडवा वामलोचना सुभद्रा देवकी सीता वेदवेदाङ्गपारगा मनस्विनी मन्युमाता महामन्युसमुद्भवा अमृत्युरमृतास्वादा पुरुहूता पुरुष्ठुता अशोच्या भिन्नविषया हिरण्यरजतप्रिया हिरण्या राजती हैमा हैमाभरणभूषिता विभ्राजमाना दुर्ज्ञेया ज्योतिष्ठोमफलप्रदा महानिद्रा समुद्भूतिरनिद्रा सत्यदेवता दीर्घा ककुद्मिनी हृद्या शान्तिदा शान्तिवर्धिनी लक्ष्म्यादिशक्तिजननी शक्तिचक्रप्रवर्तिका त्रिशक्तिजननी जन्या षडूर्मिपरिवर्जिता। सुधामा कर्मकरणी युगान्तदहनात्मिका सङ्कर्षणी जगद्धात्री कामयोनिः किरीटिनी ऐन्द्री त्रैलोक्यनमिता वैष्णवी परमेश्वरी प्रद्युम्नदयिता दात्री युग्मदृष्टिस्त्रिलोचना मदोत्कटा हंसगतिः प्रचण्डा चण्डविक्रमा वृषावेशा वियन्माता विन्ध्यपर्वतवासिनी हिमवन्मेरुनिलया कैलासगिरिवासिनी चाणूरहन्तृतनया नीतिज्ञा कामरूपिणी वेदविद्याव्रतस्नाता धर्मशीला अनिलाशना वीरभद्रप्रिया वीरा महाकामसमुद्भवा विद्याधरप्रिया सिद्धा विद्याधरनिराकृतिः आप्यायनी हरन्ती च पावनी पोषणी कला मातृकामन्मतोद्भूता वारिजा वाहनप्रिया करीषिणी सुधावाणी वीणावादनतत्परा सेविता सेविका सेव्या सिनीवाली गरुत्मती अरुन्धती हिरण्याक्षी मृगाङ्का मानदायिनी वसुप्रदा वसुमती वसोद्धारा वसुन्धरा धाराधरा वरारोहा वरावरसहस्रदा श्रीफला श्रीमती श्रीशा श्रीनिवासा शिवप्रिया श्रीधरा श्रीकरी कल्या श्रीधरार्धशरीरिणी अनन्तदृष्टिरक्षुद्रा धात्रीशा धनदप्रिया निहन्त्री दैत्यसङ्घानां सिंहिका सिंहवाहना सुषेणा चन्द्रनिलया सुकीर्तिश्चिन्नसंशया रसज्ञा रसदा रामा लेलिहानामृतस्रवा नित्योदिता स्वयं ज्योतिर् उत्सुकामृतजीवना वज्रदण्डा वज्रजिह्वा वैदेही वज्रविग्रहा मङ्गल्या मङ्गला माला मलिना मलहारिणी गान्धर्वी गारुडी चान्द्री कम्बलाश्वतरप्रिया सौदामिनी जनानन्दा भ्रुकुटीकुटिलानना कर्णिकारकरा कक्ष्या कंसप्राणापहारिणी युगन्धरा युगावर्ता त्रिसन्ध्या हर्षवर्धिनी प्रत्यक्षदेवता दिव्या दिव्यगन्धा दिवा परा शक्रासनगता शाक्री सान्ध्या चारुशरासना इष्टा विशिष्टा शिष्टेष्ठा शिष्टाशिष्टप्रपूजिता शतरूपा शतावर्ता विनतासुरभिस्सुरा सुरेन्द्रमाता सुद्युम्ना सुषुम्ना सूर्यसंस्थिता समीक्ष्या सत्प्रतिष्ठा च निवृत्तिर्ज्ञानपारगा धर्मशास्त्रार्थकुशला धर्मज्ञा धर्मवाहना धर्माधर्मविनिर्मात्री धार्मिकाणां शिवप्रिया। धर्मप्रधा धर्मशक्तिर्धर्ममयी विधर्मा विश्वधर्मिणी धर्मांतरा धर्ममयी धर्मपूर्वा धनावहा धर्मोपदेष्ट्री धर्मात्मा धर्मगम्या धराधरा कापाली शकला मूर्तिः कलाकलितविग्रहा सर्वशक्तिविनिर्मुक्ता सर्वशक्त्याश्रयाश्रया सर्वा सर्वेश्वरी सूक्ष्मा सूक्ष्मा ज्ञानस्वरूपिणी प्रधानपुरुषेशेषा महादेवैकसाक्षिणी सदाशिवा वियन्मूर्तिर्विश्वमूर्तिरमूर्तिका। एवं नाम्नां सहस्रेण स्तुत्वासौ हिमवान् गिरिः भूयः प्रणम्य भीतात्मा प्रोवाचेदं कृताञ्जलिः यदेतत् ऐश्वरं रूपं घोरं तं परमेश्वरि भीतोऽस्मि साम्प्रतं दृष्ट्वा रूपमन्यत् प्रदर्शय। एवमुक्ताथ सा देवी तेन शैलेन पार्वती संहृत्य दर्शयामास स्वरूपमपरं पुनः। नीलोत्पलदलप्रख्यं नीलोत्पलसुगन्धिकं द्विनेत्रं द्विभुजं सौम्यं नीलालकविभूषितं रक्तपादाम्बुजतलं सुरक्तकरपल्लवं श्रीमद्विशालसंवृत्तललाटतिलकोज्ज्वलं भूषितं चारु सर्वाङ्गं भूषणैरतिकोमलं दधानमसुरामालां विशालां हेमनिर्मिताम् ईषत्स्मितं सुबिम्बोष्टं नूपुरारावसंयुतं प्रसन्नवदनं दिव्यम् अनन्तमहिमास्पदं तदीदृशं समालोक्य स्वरूपं शैलसत्तमः भीतिं संत्यज्य हृष्टात्मा बभाषे परमेश्वरीम्। हिमवानुवाच अद्य मे सफलं जन्म अद्य मे सफलं तपः यन्मे साक्षात् त्वमव्यक्ता प्रसन्ना दृष्टिगोचरा त्वया सृष्टं जगत्सर्वं प्रधानाद्यं त्वयि स्थितं त्वय्येव लीयते देवी त्वमेव च परागतिः। वदन्ति केचित् त्वामेव प्रकृतिं प्रकृतेः पराम् अपरे परमार्थज्ञाः शिवेति शिवसंश्रयात् त्वयि प्रधानं पुरुषो महान् ब्रह्मा तथेश्वरः अविद्या नियतिर्माया कलाद्या शतशो भवन् त्वं हि सा परमा शक्तिः अनन्ता परमेष्ठिनी सर्वभेदविनिर्मुक्ता सर्वभेदाश्रयाश्रया। त्वामधिष्ठाय योगेशि महादेवो महेश्वरः प्रधानाद्यं जगत्कृत्स्नं करोति विकरोति च त्वय्येव संगतो देवः स्वमानन्दं समश्नुते त्वमेव परमानन्दः त्वमेवानन्ददायिनी त्वमक्षरं परं व्योम महज्ज्योतिर्निरञ्जनं शिवं सर्वगतं सूक्ष्मं परं ब्रह्म सनातनं त्वं शक्रः सर्वदेवानां ब्रह्मा ब्रह्मविदामसि वायुर्बलवतां देवी योगिनां त्वं कुमारकः ऋषीणां च वसिष्ठस्त्वं व्यासो वेदविदामसि सांख्यानां कपिलो देवो रुद्रानामसि शङ्करः। आदित्यानामुपेन्द्रस्त्वं वसूनां चैव पावकः वेदानां सामवेदस्त्वं गायत्री छन्दसामपि। अध्यात्मविद्या विद्यानां गतीनां परमागतिः माया त्वं सर्वशक्तीनां कालः कलयतामसि। ओंकारः सर्वगुह्यानां वर्णानां च द्विजोत्तमः। आश्रमाणां च गार्गस्थ्यं ईश्वराणां महेश्वरः। पुंसां त्वमेकः पुरुषः सर्वभूतहृदि स्थितः। सर्वोपनिषदां देवी गुह्योपनिषदुच्यते। ईशानश्चासि कल्पानां युगानां कृतमेव च। आदित्यः सर्वमार्गाणां वाचां देवी सरस्वती। त्वं लक्ष्मीश्चारुरूपाणां विष्णुर्माया विनामसि। अरुन्धती सतीनां त्वं सुपर्णः पततामसि। सूक्तानां पौरुषं सूक्तं सामज्येष्टं च सामसु। सावित्री चासि जाप्यानां यजुषां शतरुद्रियम्। पर्वतानां महामेरुः अनन्तो भोगिनामसि। सर्वेषां त्वं परं ब्रह्म त्वन्मयं सर्वमेव हि। रूपं तवाशेषकलाविहीनमगोचरं निर्मलमेकरूपम् अनादिमध्यान्तमनन्तमाद्यं नमामि सत्यं तमसः परस्तात्। यदेव पश्यन्ति जगत्प्रसूतिं वेदान्तविज्ञानविनिश्चितार्थाः। आनन्दमात्रं प्रणवाभिधानं तदेव रूपं शरणं प्रपद्ये। अशेषभूतान्तरसन्निविष्टं प्रधानपुंयोगवियोगहेतुं तेजोमयं जन्मविनाशहीनं प्राणाभिधानं प्रणतोऽस्मि रूपम्। आद्यन्तहीनं जगदात्मभूतं विभिन्नसंस्थं प्रकृतेः परस्तात्। कूटस्थमव्यक्तवपुस्तथैव नमामि रूपं पुरुषाभिधानम्। सर्वाश्रयं सर्वजगद्विधानं सर्वत्रगं जन्मविनाशहीनं सूक्ष्मं विचित्रं त्रिगुणं प्रधानं नतोऽस्मि ते रूपमरूपभेदम्। आद्यं महान्तं पुरुषात्मरूपं प्रकृत्यवस्थं त्रिगुणात्मबीजम्। ऐश्वर्यविज्ञानविरागधर्मैः समन्वितं देवि नतोऽस्मि रूपम्। विसप्तलोकात्मकमम्भुसंस्थं विचित्रभेदं पुरुषैकनाथम्। अनन्तभूतैरधिवासितं ते नतोऽस्मि रूपं जगदण्डसंज्ञम्। अशेषवेदात्मकमेकमाद्यं स्वतेजसा पूरितलोकभेदं त्रिकालहेतुं परमेष्टिसंज्ञं नमामि रूपं रविमण्डलस्थं। सहस्रमूर्धानमनन्तशक्तिं सहस्रबाहुं पुरुषं पुराणं शयानमन्तः सलिले तथैव नारायणाख्यं प्रणतोऽस्मि रूपम्। दंष्ट्राकराळं त्रिदिशाभिवन्द्यं युगान्तकालानलकल्परूपम्। अशेषभूताण्डविनाशहेतुं नमामि रूपं तव कालसंज्ञम्। फणासहस्रेण विराजमानं भोगीन्द्रमुख्यैरभिपूज्यमानं जनार्दनारूढतनुं प्रसुप्तं नतोऽस्मि रूपं तव शेषसंज्ञम्। अव्याहतैश्वर्यमयुग्मनेत्रं ब्रह्मामृतानन्दरसज्ञमेकं युगान्तशेषं दिवि नृत्यमानं नतोऽस्मि रूपं तव रुद्रसंज्ञम्। प्रहीणशोकं विमलं पवित्रं सुरासुरैरर्चितपादपद्मं सुकोमलं देवि विभासि शुभ्रं। Namami te rupamidam Bhavani. Om Namastestu Mahadevi, Namaste Parameshwari, Namo Bhagavati Shani, Shivayaite Namo Namaha, Tvanmayoham, Tvadhadarastvameva cha gatirmama, Tvameva sharanam yasye, Prasida Parameshwari, Maya nasti samo loke devo va danavopi va, Jaganmataiva matputri sambhuta tapasa yatah, Yesha tavambika devi kilabhut pitrukanyaka, Mena shesha jaganmaturaho punyasya gauravam. Pahi mamamareshani menaya saha sarvada, Namami tava padabjam prajami sharanam shivam.